अस्याम ईपीजी पाठशालायां भवतां सर्वेषां स्वागतं व्याहरामि। अहं डॉक्टर शंभु कुमार झा जगद्गुरु रामानंदाचार्य राजस्थान संस्कृत विश्वविद्यालये वेद विभागे प्राध्यापकोऽस्मि। अद्यतनीयः पाठः वर्तते अर्थपरिवर्तनम्। अर्थपरिवर्तनं भाषाविज्ञानस्य प्रमुखः पक्षः। तर्हि भाषाविज्ञाने अर्थपरिवर्तनं कथं स्वीकृतम्? अस्माकं शास्त्रे प्राचीनतमे शास्त्रे च अर्थपरिवर्तनं दृश्यते। कालेन अर्थपरिवर्तनं संभवति। एष एव सिद्धान्तः यास्काचार्यस्य वर्तते। बहुत्र यास्काचार्यः ग्रन्थे निर्वचन प्रक्रियायां प्रदर्शयति यत् अयं शब्दः पुरातन काले अस्याम् अवस्थायाम् आसीत्। अस्य शब्दस्य यात्रा कालः वर्तते। तत्र वृत्तिभेदेन अस्य शब्दस्य इयं स्थितिः सम्प्रति वर्तते। अत्र भाषाविज्ञानस्य अर्थपरिवर्तने द्वौ मार्गौ प्रशस्तौ वर्तेते। प्रथमस्तावत् मार्गः वर्तते केन्द्रापगामी प्रवृत्तिः, द्वितीयः वर्तते केन्द्राधिगामी प्रवृत्तिः। भाषाविज्ञाने केन्द्रापगामी प्रवृत्तिः किं भवति? केन्द्रात् अपगमनं। केन्द्रात् अपगमनं नाम दूरे गमनं, स्वेच्छाचरणं। केवलं भाषायाः येन केन प्रकारेण सन्देशप्रवाहः यथा भवेत् तथा उच्चारणमात्रे अवसरः। अत्र केन्द्रापगामी प्रवृत्तौ अनेके लेखकाः, पाठकाः, सामान्याः कृषकाः, मनोरञ्जनकर्तारश्च विद्यन्ते। अत्र संख्यायां जनाः अनेके भवन्ति। अत्र उदात्तवादिनः लेखकाः सन्ति ये भाषान्तरात् शब्दानां संकलनं कृत्वा पठन्ति, लिखन्ति च। तत्रैव केन्द्राधिगामी प्रवृत्तिः क्लिष्टा वर्तते। अस्यां प्रवृत्तौ व्याकरणस्य नियमानां तथा च प्राचीनानां कार्यक्रमाणाम् आदरः वर्तते। व्याकरणस्य ये नियमाः यथातथ्येन तत्र परिपाल्यन्ते। यथा व्याकरणं वदति तथैव तस्य प्रयोगः स्यात्, तथैव तस्य नियमः भवेत्, तथैव तस्य लोके प्रचारः प्रसारः भवेत्। तत्र शिथिलीकरणं न भवति। तस्मात् अत्र केचन एव विरलाः लेखकाः, विद्वांसः एव सम्मिलिताः भवन्ति। अर्थपरिवर्तनस्य विषयाः विद्यन्ते, तेषां पुनः निर्वाहं करिष्ये। परिवर्तनं विकाराय विकासाय वा भवति। वैज्ञानिकं मौलिकं कारणं किमस्ति? समाजे अस्य क्व प्रभावः? अर्थनिर्माणे वाक्यावल्यां च प्रभावः अस्य कथमस्ति? परिवर्तनस्य काचित् पद्धतिः वर्तते। अर्थः प्रयोजनम् इति पूर्वमेव निरूपितम्। अर्थः प्रयोजनम् अस्ति। अर्थपरिवर्तनं कथं भवति इति प्रश्नः सामान्येन उदेति। सामान्यम् उत्तरं लभ्यते अर्थाय, अर्थात् प्रयोजनाय अर्थपरिवर्तनं स्वीकृतम्। किमत्र प्रयोजनम् आपतितं? यत् परिवर्तनं विधीयते शब्दानाम् अनेकार्थवाचकत्वं तावत् सिद्ध्यति। शब्दः एकस्मिन्नेव अर्थे नियतो नास्ति। अर्थबाहुल्यात् भेदाच्च यथायथं निर्धारणं भवति तथैव विज्ञो वदति परिवर्तनं कृतम्। अयमाशयः वर्तते महाभाष्यस्य प्रसिद्धः टीकाकारः कैयटस्य। यद्येकः शब्दः एकस्मिन्नर्थे नियतः स्यात् तत् एतद्युज्यते वक्तुं। यतस्तु अनियमः ततः प्रकृतेरेव सर्वे अर्थाः स्युः। नागेशः
कैयतस्य भावं प्रकटयन्नाह प्रकृति प्रत्ययो अर्थः नियतः नास्ति। एकस्य शब्दस्य अनेकार्थ ज्ञापनं विकासाय कल्प्यते। परिवर्तनम् ईशोपनिषदि च संकेतितं यत् किंच जगत्यां जगत् मंत्रांशेऽस्मिन् जगत् शब्दः गतिवाचकः। अस्मिन् संसारे सर्वे पदार्थाः गतिमन्तः मन्यन्ते। भाषापि प्रवाहयुता भवति। ब्राह्मणग्रन्थे निरुक्ते च शब्दस्य यात्रा विषये गभीरं चिन्तनं वर्तते। अत्यति परोक्षवृत्तिः परोक्षवृत्तिः प्रत्यक्षवृत्तिः। यह शब्दः वर्तमान समये यस्मिन् रूपे दृश्यते अति प्राचीन काले तस्य शब्दस्य स्वरूपं पृथक् आसीत्। निर्वचनस्य सकलः नियमः वृत्त्याश्रितो भवति। यास्काचार्यः परिवर्तनस्य संकेतं करोति। गमनकारणात् पृथिवी गौर्भवति। उक्तं गौरिति पृथिवी नामधेयम्। पृथिव्यां गतिरस्ति इति प्राचीनैः नवीनैश्च स्वीकृतम्। अर्थविस्तारे गमनकारणात् गमनधर्माच्च पशुविशेषोऽपि गौः-पदेन उच्यते। पुनरग्रे दुग्धचर्मासनचर्मादि शब्दानां कृते च अस्य गोपदस्य अर्थविस्तारः जातः। ज्यापि गौरुच्यते आदित्योऽपि गौरुच्यते सुषुम्नाख्यः सूर्यरश्मिरपि गौरुच्यते। सर्वेऽपि रश्मयः गाव उच्यन्ते। अनेन प्रकारेण वेदवाक्येन यास्काचार्यः अर्थविस्तारं निरूपितवान्। यथा अर्थविस्तारो भवति तथैव अर्थसङ्कोचोऽपि जायते। तक्षणकर्मयोगात् तक्षः इत्युच्यते। परन्तु ये केचन तक्षणकर्म कुर्वन्ति ते सर्वे तक्षाः न भवन्ति। यथा चाह यास्केन पश्यामः समानकर्मणां नामधेयप्रतिलम्भम् एकेषां नैकेषां। यथा तक्षा परिव्राजको जीवनो भूमिज इति। अर्थसङ्कोचस्य अत्रायं संकेतः रूढ्यर्थप्रतिपादने ज्ञायते। रूढार्थकः शब्दः भवति न वा इत्यत्र महाभाष्यकारस्य पक्षः। युक्तं पुनर्यत् नियतविषयानां शब्दाः स्युः बाढं युक्तम् अन्यत्रापि तद्विषयदर्शनात्। अर्थादेशोऽपि क्वचित् भाषायां श्रूयते। शालीनकौपीने अधृष्टकार्ययोः सूत्रस्य भाष्ये पतञ्जलिः आह कौपीन शब्दोऽत्र अकार्यार्थे कुकृत्यस्य कृते वर्तते। कूपे पतनमिव गर्हितं कार्यमेतत्। इदानीं कौपीन शब्दः वस्त्रविशेषस्य कृते प्रयुज्यते। तथैव भ्रातृव्यः शब्दः भ्रातृपुत्रस्य कृते आसीत्। परन्तु भ्रातृव्यस्य वधाय इति मन्तवर्णं दृष्ट्वा भगवान् पाणिनिः व्यत्सपत्ने इति सूत्रं रचयामास। अस्य सूत्रस्य भाष्ये लिखति भ्रातृशब्दः अपत्यार्थं परित्यज्य शत्रुवाचकः सम्प्रति वर्तते। सपत्न शब्दः शत्रुपर्यायः। एतेषु प्रयोगेषु अर्थादेशः प्रतीयते। अर्थविकासः अर्थसङ्कोचः अर्थादेशश्च अर्थपरिवर्तनम् एव निरूपयन्ति। अद्यतनीये समाजे संस्कृतस्य तथाविधः प्रचारः प्रसारः न दृश्यते यत्र अर्थपरिवर्तनं दृष्टिपथम् आगच्छेत्। अन्यासां भाषायां प्रतिदिनं तत्परिवर्तनम् आयाति याति च। विशिष्य सञ्चारतन्त्रमाध्यमेन प्रतिक्षणं नवीनं किञ्चित् भवति। मनोरञ्जनस्य यानि साधनानि दृश्यश्रव्यानि विद्यन्ते तेषां क्रमः वक्तुं न शक्यते। भूमण्डलीकरणस्य प्रभावः अर्थपरिवर्तनेऽपि विद्यत एव। अर्थविस्तारः शब्दो यदा मौलिकम् अर्थं नानार्थेषु विस्तारयति अर्थविस्तारः सम्भवति। सामान्येन
यथा संस्कार शब्दः नानार्थवाचको दृश्यते। कर्मकाण्डे जलेनाचमनं संस्कारः। धर्मशास्त्रे षोडश संस्काराः प्रसिद्धाः। व्याकरणे शब्द संस्कारः। सर्वत्र शुद्ध्यर्थे प्रसिद्धः संस्कारः शब्दः पंचभूत संस्कारः। असभ्यस्य कृते संस्कारहीनः प्रतिभाति। अयं भर्तृहरिः अर्थविस्तार विषये कथयति। क्वचित् शब्दस्य गुणप्रधानभावः अविवक्षितो भवति। अपरत्र च अर्थस्य सामीप्यं ज्ञाने कारणं न भवति। एकस्मिन् स्थले शब्देन यः अर्थः नैव प्रतिपादितः तस्य ज्ञानं भवति। अन्यस्मिन् स्थाने प्रधानोऽर्थः अन्यस्य ज्ञापको भवति। उक्तं च क्वचित् गुणप्रधानत्वम् अर्थानाम् अविवक्षितं क्वचित् सान्निध्यमप्येषां प्रतिपत्तावकारिणम्। यच्चानुपात्तं शब्देन तत् कस्मिंश्चित् प्रतीयते क्वचित् प्रधानमेवार्थो भवत्यन्यस्य लक्षणम्। अर्थविषये चत्वारः सिद्धान्ताः सन्ति। गुणप्रधानस्य विपर्ययः, पदार्थस्य एकदेशस्य अविवक्षा, समस्तस्य पदार्थस्य अविवक्षा, प्राप्तस्य अर्थस्य अन्यार्थे संग्रहः। अयं भावः पुण्यराजस्य वर्तते। उक्तं च टीकायाम्। अत्र च गुणप्रधानता विपर्ययः पदार्थैकदेशा विवक्षा, सकल पदार्था विवक्षा, उपात्त पदार्था परित्यागे नैवान्यार्थोपलक्षणम् इति प्रकार चतुष्टयस्योद्देशः कृतः। अर्थविस्तार संदर्भे भर्तृहरेः गंभीरं चिन्तनं दृश्यते। दीपः यथा घटादि पदार्थानां दर्शनाय प्रयुज्यते, परन्तु दीपः अभीष्टं पदार्थं प्रकाशयति। तेन सह साहचर्यात् सामीप्याच्च अन्यानपि पदार्थान् तस्मिन् क्षणे प्रकाशयति। शब्दस्य च एषा गतिः सामीप्यात् अर्थान्तरं क्वचित् निरूपयति, मुख्यार्थं द्योतयति, सहैव अनपेक्षितम् अपि अर्थं निगमयति। सान्निध्यादेव अयं चमत्कारः शब्दस्य यथा संसर्गिषु तथार्थेषु शब्दो येन प्रयुज्यते तस्मात् प्रयोजकात् अन्यान् अपि प्रत्यायत्यसौ। तथा शब्दोऽपि कस्मिंश्चित् प्रत्याय्यार्थो विवक्षिते अविवक्षितमप्यर्थं प्रकाशयति सन्निधेः। अत्र अर्थविस्तारा प्रकटनाय द्वित्राः शब्दाः उदाह्रियन्ते। यथा तैलम्, तिलेभ्यः तैलम् इति प्रसिद्धम्। तिलानां रसः तैलं स्निग्धं तत्त्वम्। अद्य अर्थविस्तारः दृश्यते। सर्षपतैलं, नारिकेलतैलम्, अतसीतैलम्, ऐरण्डतैलम्। सर्वत्र तैलशब्दः किं बहुना मृत्तिकातैलम् अपि केरोसिन् इत्यस्य कृते प्रयुज्यते। कुशलः, कुशानलातीति कुशलः। कुशोत्पाटनं कर्म क्लिष्टं वर्तते। कुशपत्रात् मूलाच्च बिभेति जनः। पत्रेण कर्तनं मूलेन च वेधनं संभाव्यते, परन्तु यः वेधनं विना उत्पाटनं करोति स्म असौ कुशलपदवाच्य आसीत्। अस्यार्थविस्तारः दृश्यते। चतुरस्य निपुणस्य च कृते शब्दोऽयं प्रयुज्यते। ब्राह्मणं कुशलं पृच्छेत् छत्रबन्धो मनामयम् इत्यपि धर्मशास्त्रे श्रूयते। शिष्टाचाराय च शब्दस्यास्य प्रयोगः। पत्रं शब्दोऽयं वृक्षस्य पत्राणां कृते प्रयुज्यते। अर्थविस्तारकारणात् सन्देशपत्रं, मासिकपत्रम्, आवेदनपत्रं, भूर्जपत्रम् अथवा प्राचीनकाले वृक्षपत्रेषु लेखनं भवति स्म, तस्मात् पत्रम्। गोष्ठशब्दः गवां स्थानम् आसीत्।
अस्थविस्तारात् साम्याच्च स्थानविशेषस्य कृते प्रयुक्तो भवति। गोशब्दः अविवक्षितः। गोष्ठादयः स्थानादिषु पशूनाम् आदिभ्यः अभिगोष्ठं गोगोष्ठम् इति प्रयोगः। कट शब्दस्य मुख्यार्थः रज्जुः वर्तते। वीरण समूहस्य च वाचकः आसीत्। अर्थपरिवर्तनं यथा समूहमात्रस्य कृते कट शब्दः प्रयुज्यते तस्मात् कात्यायनो ब्रूते संघाते कट च अविकटः मेषानां समूहः अश्वकटः घोटकानां समूहः उष्ट्रकटः उष्ट्राणां समूहः। एकः शब्दो वर्तते परश्वः। अस्यार्थः आसीत् तृतीयो दिवसः उपासंसनीयः कालः। इदानीम् अयं शब्दः हिंदी भाषायां परशु व्यतीतस्य कालस्यापि कृते युज्यते। संस्कृते परश्वः उपासंसनीयः कालः प्रतीक्षमाणः एव दिवसः अत्र भवति। हीनस्य गतस्य तृतीयदिवसस्य कृते परह्यः इत्येव साधुः। अन्ये च काश्चन संज्ञाः विद्यन्ते यासां विस्तारः श्रूयते। कलहप्रियस्य कृते रावणः, कंसः, धार्मिकस्य कृते युधिष्ठिरः, पिशुनस्य कृते नारदः। सर्वत्र अर्थविस्तारः एव दृश्यते। अर्थसंकोचः अनेकार्थ संपादकः शब्दः सर्वार्थवाचकः शब्दः इति बहुधा श्रुतम्। शब्दस्य शक्तिः अनन्ता विद्यन्ते। तथापि यदा कश्चित् शब्दः अर्थविशेषे नियतो भवति तदा तदेवम् अर्थं भाषते। शब्दस्य अपरिमेया शक्तिः तत्र न करोति कार्यम्। कैयटो लिखति सर्वार्थाभिधान शक्तियुक्तः शब्दो यदा विशिष्टेरथे संव्यवहाराय नियम्यते तदा तत्रैव प्रतीतिं जनयति। अर्थसंकोचस्य अनेकानि उदाहरणानि विद्यन्ते। अनेकार्थकः शब्दः एकार्थे नियम्यते। उक्तं च नागेशभट्टेन। अवयवप्रसिद्धेः समुदाय प्रसिद्धिर्बलीयसी। मृग शब्दः प्राचीन काले वन्यजीवानां कृते आसीत्। वनेचरेषु श्रेष्ठ गुणधारणात् सिंहः मृगपदवाच्यः प्रसिद्धः। शनैः शनैः मृग शब्दः पशुविशेषस्य कृते एव प्रयुज्यते। इदानीं मृगपदात् सामान्यस्य पशोर्बोधः नैर्भवते। मृगचर्म च लोके प्रसिद्धः। पशुविशिष्टस्यैव चर्म अत्र उपन्यस्तं। पुराकाले शाखामृगः शब्दः वानरस्य कृते प्रचलित आसीत्। वेदे मृगो न भीमः इत्यस्यार्थः सिंह इव भयङ्करः इत्यर्थः। अत्र मृगपदेन सिंहो गम्यते। श्राद्धः श्रद्धया दीयते दानमिति। इदानीम् अर्थसंकोचवशात् अस्य मृत्युकार्यमुद्दिश्यैव प्रयोगः। अनेन प्रकारेण अस्य शब्दस्य अर्थसंकोचः समाजे दृश्यते। निपातार्थप्रसंगे यास्कः अर्थसंकोचस्य उदाहरणं प्रस्तौति। वेदे अर्थविस्तारो लभ्यते तत्र लोके संकोचः यथा नेति प्रतिषेधार्थीयो भाषायाम् उभयमन्वध्यायम् न इति निपातः। लोके निषेधार्थकः वेदे च उपमार्थकः निषेधार्थकश्च। समासात् अर्थसंकोचः वायुभक्षः पश्यतो हरः। उपसर्गयोगात् अर्थसंकोचः अनुनयः विनयः निर्णयः। विशेषयोगात् अर्थसंकोचः शुक्लपटः गंगाजलम। पारिभाषिशब्दात् अर्थसंकोचः तथा आगमः वृद्धिः। संज्ञाकरणात् अर्थसंकोचः साहित्यं वेदः उपनिषद इति। तद्धित कृदन्तयोगाच्च अर्थसंकोचः। एवं बहुभिः कारणैः
अर्थसंकोचो जायते। अस्या भाषायां कियत् प्रयोजनमस्ति यदि विचारः क्रियते अवश्यमेव व्यवहारे सिद्ध्यते प्रयोजनमस्य। व्यवहाराय पृथक् पृथक् ज्ञानाय च संकोचः स्वीकृतः। यथा आदित्य शब्दः अदितेः अपत्यं पुमान् आदित्यः, अदितेः 12 पुत्राः ख्याताः वर्तन्ते। अत्रेदानीम् अर्थसंकोचः दृश्यते। सूर्याय आदित्य शब्दः विद्वद्भिः पठ्यते न 12 भाषायाः विकासे अर्थसंकोचस्य महत्त्वं सर्वैः अंगीकृतम्। विकासः यदा वर्धते लोके निजः परोवादः आगच्छति। वैशिष्ट्य प्रदर्शनाय अर्थः संकुचितः। जाति व्यवस्थायाः मूले अर्थसंकोचस्य प्रामुख्येन योगदानं वर्तते। अर्थः स्वयमेव संकुचितो भवति अथवा मनुष्याणां प्रबुद्धानां च प्रयासः अत्र समाधानं वर्तते। जनानां प्रयास एव अर्थसंकोचे कारणभूतः। पाश्चात्यः भाषाविज्ञः ब्रील महोदयः कथयति यत्र राष्ट्रं जातिः वा अतिशयेन उन्नतो वर्तते विकसितो वा भवति तस्य भाषायाम् अर्थसंकोचस्य समुचितम् उदाहरणं प्राप्यते। भाषा विकासेन सह अस्य गाढः सम्बन्धः। अर्थादेशः यदा कश्चित् शब्दः प्रसिद्धम् अर्थं परित्यज्य नवीनमेव अर्थं भासते अर्थादेशः स भवति। गुणप्रधानता सकल पदार्थ विवक्षा शब्दस्य यः मुख्योऽर्थः स गौणो भवति। गौणस्य मुख्यार्थो भवति। शब्दस्य वास्तविकः अर्थः अविवक्षितो भवति तथा नूतनः कश्चित् अर्थः सम्पद्यते। अत्रेदं ध्यातव्यं वर्तते अर्थविस्तारे अर्थस्य क्षेत्रं वर्धते। अर्थसंकोचे अर्थस्य क्षेत्रं हीयते न्यूनं भवति। अर्थादेशे न वर्धते न क्षीयते अपितु अर्थ परिवर्तनं भवति। उदाहरणं यथा मौनम्। अस्य सिद्धिः मुनि शब्दात् भवति। मनन धर्मयुतो मुनिः शान्त्यर्थं मौनं धारयते स्म अन्यथा भाषण दोषात् विरामः। शनैः शनैः मुख्यार्थः लुप्तः गौणार्थश्च प्रचलितः। सभायां परिषदि कश्चित् सदस्यः न किञ्चित् ब्रूते तत्र अभिप्रायो भवति मौनं स्वीकारलक्षणम्। इदानीं वाग्यमस्य कृते मौनधारणाय शब्दार्थः गृह्यते। पाखण्डः। एवं श्रूयते अशोक महाराजस्य काले साधूनाम् एकः सम्प्रदायः आसीत् पाखण्ड नामधेयः। लोके अस्य सम्प्रदायस्य कीर्तिः प्रसृता। अशोकः प्रसन्नो भूत्वा तेभ्यः दानं ददौ। कालान्तरे ते साधवः भ्रष्टाः अभवन्। पुनः पाखण्ड शब्दः दुष्टानां भ्रष्टानां शास्त्रविरुद्धानां च कृते प्रयुक्तः। असुरः। अस्य प्राचीनतमोऽर्थः देवता भवति। असूनर् प्राणान् राति लाति इति असुरः कालान्तरे राक्षसस्य कृते प्रयोगो दृश्यते। दुहिता। प्राचीनः शब्दः दुह धातुः सकाशात् निष्पन्नः दोहनकर्तृ स्त्री इति यास्को ब्रूते दुहिता दुर्हिता दूरेहिता भवति। अस्यायमर्थः सम्प्रति न लभ्यते। कुमारिकायाः कृते दुहिता शब्दः पठ्यते। अयमत्र अर्थादेशः। एवं बहुविधाः शब्दाः सन्ति। वैदिकम् उदाहरणं तावत् दीयते। वेदे कविशब्दः क्रान्तदर्शिने प्रयुक्त आसीत्।
यथा कविर्मनीषी परिभो स्वयंभोः वर्तमाने पद्यानां रचनाकारः कविर्भवति। गद्यलेखने दक्षो वर्तते तथापि श्लोकनिर्माणे गतिर्नास्ति चेत् नासौ कविर्भवति। वेदे अप्सरशब्दः औषधि रश्मि नक्षत्र प्रभृतीनां शब्दानां वाचकः आसीत्। लोके दिव्यस्त्रीणां कृते क्वचित् जातिविशेषस्य कृते श्रूयते। यथा सूर्यो गन्धर्वस्तस्य मरीचयोऽप्सरसः चन्द्रमा गन्धर्वस्तस्य नक्षत्राण्यप्सरसः। अर्थादेशोऽपि भाषायाः माहात्म्यं प्रकाशयति। अर्थोत्कर्षः यदा कश्चित् शब्दः प्राचीनतरं निकृष्टम् अर्थं विहाय अर्थपरिवर्तनकारणात् उत्कृष्टम् अर्थं निरूपयति तदा अर्थोत्कर्षः मन्यते। अर्थस्य उत्कर्षः श्लाघनीयः अर्थः। प्रसंगात् एकः श्लोकः स्मर्यते। अयुक्तं स्वामिनो युक्तं युक्तं नीचस्य दूषणम् अमृतं राहवे मृत्युः विषं शंकरभूषणम्। अमृतं मृत्युवारणाय भवति परन्तु नीच कर्मयुतः राहुः अमृतं पीत्वा मृत्युं प्राप्तवान्। विषं सदा मृत्यवे भवति परन्तु स्वामी भगवान् शंकरः विषपानं कृत्वा अलंकृतो भवत्। शब्दस्यापि एषा गतिः भवति। उदाहरणं साहसः। साहस शब्दः संस्कृतस्य शब्दः प्राचीनकाले दूषणार्थे प्रयुक्त आसीत्। वधाय तेनाय परस्त्रीगमनाय असत्यभाषणाय च अस्य प्रयोगो भवति स्म। मनुष्यमारणं स्तेयं परदाराभिमर्शनं पारुष्यम् अनृतं चैव साहसं पंचधा स्मृतम्। कालांतरे अस्य प्रयोगः पराक्रम प्रदर्शनाय वीरभावद्योतनाय खलनिग्रहाय च दृश्यते। इदानीं कश्चित् साहसिकं कार्यं कृत्वा गौरवम् अनुभवति। तथैव मुग्धः शब्दः मूढार्थे पठितः आसीत्। अद्य सौन्दर्यं दृष्ट्वा मोहितो भवति मानवः। मुग्धा नायिका च साहित्ये प्रसिद्धा। सभ्यः शब्दः सभायां साधुः। वैदिक काले सभात समितिश्च प्रजापतेर्दुहितरौ सभायां द्यूतक्रीडायाः प्रचलनम् अभवत्। शनैः शनैः अस्य उत्कर्षः सम्पन्नः। योग्यस्य कृते विनीतस्य कृते सुसंस्कृतस्य च कृते सभ्य शब्दः सम्प्रति प्रचलितः। अर्थापकर्षः। अर्थ परिवर्तने यदा शब्दः निकृष्टं नीचतरम् अर्थं निरूपयति तदा अर्थापकर्षो मन्यते। प्रारंभे तादृशः शब्दः उत्कृष्टार्थ प्रकाशकः आसीत्। यः असुरः प्रथमं प्रदर्शितः आदौ देवतार्थवाचकः असुर शब्दः राक्षसस्य कृते परिवर्तितः अत्र वर्तते अर्थापकर्षः। जुगुप्सा शब्दः गुपुरक्षणे इत्यस्मात् धातोः सिद्धोऽयं शब्दः अस्यापकर्षो जातः। जुगुप्सा इत्युक्ते घृणार्थे प्रयुज्यते। अभियुक्तानां नामादौ श्री शब्दः प्रयुज्यते। अर्थ परिवर्तनेन अपकर्षणेन च अपराधिनः कृते प्रयुक्तो भवति अभियुक्त शब्दः। हरिजनः अस्यार्थः आसीत् प्राचीन संस्कृते भक्तः। सम्प्रति अस्पृश्याणां कृते वर्तते। यद्यपि अस्पृश्यः इदानीं भारतीय संविधाने न कोऽपि अस्ति न भवति समाजे च न अवलोक्यते तथापि अर्थापकर्षः दृश्यते। लुञ्चितः। अस्य शब्दस्य प्रयोगः जैन संप्रदाये साधूनां
केशलुञ्चन क्रियायां भवति स्म। सम्प्रति लुञ्चकः शब्दः निन्दार्थे प्रयुज्यते। शौचः शौच शब्दः शुच धातोः सकाशात् निष्पन्नः पवित्रार्थवाचकः। हिंदी भाषायाम् अस्य प्रयोगः वर्तमान मलत्यागकर्मणि श्रूयते। संस्कृते च शौचालयः एतस्मादेव। अर्थापकर्षस्य भाषायां महत्त्वं बहुभिः प्रकारैः दृश्यते। यः शब्दः अर्थापकर्षात् अश्लीलः भवति शनैः शनैः सभ्यः सशब्दः अश्लीलः शब्दसङ्घात् बहिः क्रियते। नवीनः तत्र शब्दः पुनः दीयते। अर्थपरिवर्तनस्य कारणानि। अर्थविकासस्य पञ्चमार्गाः समालोचिताः। तेषां लक्षणपूर्वकम् उदाहरणसहितं विवरणम् उपस्थापितं ते सन्ति। अर्थविस्तारः, अर्थसङ्कोचः, अर्थादेशः, अर्थोत्कर्षः, अर्थापकर्षः। केचन अतिरिक्ताः सिद्धान्ताश्च डॉक्टर श्यामसुन्दर प्रभृतिभिः भाषावैज्ञानिकैः कल्पिताः। अर्थापदेशः यत्र निकृष्टस्य अर्थस्य कृते उत्तमः शब्दः प्रयुक्तो भवति, यथा मृत्युरभवत्, स्वर्गवासो भवत्, दिवङ्गतः इति शब्दः। मूर्तीकरणम् यत्र अमूर्तस्य स्थाने मूर्त अर्थस्य प्रयोगो भवेत्। संतान शब्दः वंशनैरन्तर्यस्य अविच्छिन्नतायाः परिचायकः आसीत्। सम्प्रति पुत्राय पुत्र्यै च संतान शब्दः श्रूयते। अमूर्तीकरणम् यदा शब्दस्य भावार्थः मूर्तरूपं गृह्णाति, यथा अयं जनः निरंकुशो जातः, तस्मात् अंकुशस्य प्रयोजनं वर्तते। प्रयोगेऽस्मिन् अंकुश शब्दः आयुधस्य वाचको नास्ति, प्रत्युत नियन्त्रणाय प्रयुक्तः। एतेषां त्रयाणां पृथक् सह कल्पना या प्रस्तुता पिष्टपेषणमेव प्रतिभाति। पंचसु मार्गेषु एतेषां समावेशः भवितुमर्हति। भाषायां परिवर्तनं कालानुरोधेन भवति। अत्र विचारस्यावसरः अवश्यमेव प्रतीयते। किं कारणमस्ति येन परिवर्तनं भवति? बाह्ये जगति यथा परिवर्तनं प्रतिदिनं दृश्यते, वातावरणे व्यवहारे चेदं परिवर्तनं मनुष्याणां मनोभावम् आकर्षयति उद्वेलयति च। मनसि विचाराणाम् आवेगः उदेति। सर्वम् अनुकूलं प्रतिकूलं चाकलय्य नैजं भावं प्रेषयति जनः। दर्शनात् श्रवणाच्च विशेषेण मनसि भावः उत्पद्यते। स च भावः शब्दरूपेण अन्तर्निहितं विचारं रागं द्वेषं च अभिव्यञ्जयते। स्वभावतः परिवर्तनं भवति। अयं विषयः सर्वथा मनोवैज्ञानिकः प्रतिभाति। मनोविज्ञानस्य निरूपणं स्वल्पेन आयासेन कदाचिदपि न भविष्यति। यतो हि यावन्तो मनुष्याः विद्यन्ते संसारे, तावन्ति मनांसि विद्यन्ते। सर्वेषां मनः पृथक् पृथक् भवति इति ऋग्वेदस्य कथनं वर्तते। अक्षणवन्तः कर्णवन्तः सखायः मनोजवे स्वसमा बभूवुः। बाह्याकृतिः क्वचित् समाना भवेत्, परन्तु मनः पृथक् एव भवति। मनोविकारः भावश्च पृथक् पृथक् सज्जितः। अर्थपरिवर्तनस्य नियमानाम् अध्ययनं तथापि आवश्यकं कार्यम्। इदं सुनिश्चितं नास्ति यत् एतावत् परिवर्तनं जातम् एतच्च अवशिष्यते। कालोऽपि नैव निर्धारितः कदा भविष्यति परिवर्तनं। मानवानां संघः यावत् कालपर्यन्तं मर्त्यलोके स्थास्यन्ति,
परिवर्तनं निरन्तर्येण भविष्यति भवति च। अस्मिन् सन्दर्भे ये विद्वांसः कार्यं कृतवन्तः तेषां मध्ये महान् वैचारिको भेदो दृश्यते। भारतीयानां मतं शब्दशक्ति विषये विद्यते। पाश्चात्यचिन्तकानां च एका पंक्तिः वर्तते। तस्यां पंक्तौ फ्रांसदेशीयः भाषावैज्ञानिकः ब्रील महोदयः अग्रगण्यः विभाति। अन्ये सन्ति अमेरिकादेशस्थः टक्करः ओड्गिन् रिचर्ड्स् बालपोल सदृशः विद्वांसः। लाक्षणिकः प्रयोगः भावाभिव्यक्तये सामाजिको जनः भाषायाम् अलङ्कारिकं प्रयोगं करोति। अलङ्कारात् अथ परिवर्तनं संभवति। अलङ्कारात् भाषायां चमत्कारः प्रभावश्च उत्पद्येते। मनुष्यः सदा प्रभावोत्पादनाय वैदुष्य प्रदर्शनाय च सालङ्कारां भाषां प्रयुक्ते। एतादृशानां लाक्षणिकानां शब्दानां बहुत्र उदाहरणं मिलति। मनुष्यः अलङ्कार प्रदर्शने निर्जीव अपि सजीववत् वर्णयते। अथर्ववेदस्य उत्कृष्टम् उदाहरणम् अत्र दीयते। माता भूमिः पुत्रोऽहं पृथिव्याः इत्यत्र भूमौ मातृत्वकल्पना निर्जीवे पदार्थे अंगानां निरूपणं यथा श्रीफलस्य नेत्रं घटस्य मुखं पुस्तकस्य पृष्ठं छन्दसि चरणव्यवस्था च मधुरं संगीतं नीरसं काव्यं सर्वत्र लाक्षणिकः प्रयोगः। मधुरं मिष्टान्नं भवति यस्य भोजनं क्रियते। संगीतं मधुरं केवलम् अलङ्काराय प्रयुज्यते। अनेन प्रकारेण अत्र अर्थपरिवर्तनं समीक्षितम्। अर्थपरिवर्तनस्य बहूनि कारणानि बहूनि लक्षणानि विद्यन्ते समाजे। सर्वत्र अर्थपरिवर्तनं जनः कर्तुम् उत्सुको भवति। विद्वान् वा लेखको वा सामान्यः जनो वा सदा अर्थपरिवर्तनाय अर्थसङ्कोचाय अर्थापकर्षाय सर्वदा तत्परो दृश्यते। अर्थपरिवर्तनस्य महत्त्वं यो न जानाति तस्य कृते तु समाजे व्यवहारे क्लेशः भवति। यतो हि व्यङ्ग्यभावः यावत् कालं व्यङ्ग्यस्य ज्ञानं न स्यात् तावत् ध्वनेः ज्ञानं कथं भविष्यति। ध्वनिकाव्यस्य यथा प्रतिष्ठा संसारे तथा च विदुषां समाजे परिसरि भवति तद्वदेव तो अर्थपरिवर्तनस्य प्रतिष्ठा गीयते लोकैः समर्थ्यते च। तस्मात् अर्थपरिवर्तनस्य ज्ञानम् अवश्यमेव कार्यम्। इदानीम् अद्यतनीयः सप्तमः पाठः अर्थपरिवर्तनं परिपूर्णं समाप्तः। नमस्कारः, धन्यवादः।